नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। अस्तु, कालः जातः, प्रारभ्यते। आदिशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। परमादरणीयानां सर्वतन्त्रस्वतन्त्राणाम् अस्मद्विद्यागुरूणां चरणारविन्दयोः साष्टाङ्गं प्रणिपत्य अस्माकं सर्वेषां पूज्यानां पूतान्तःकरणानाम् अध्यापनैकव्रतानां छात्रहितैषिणां स्वामिचरणानां पादपद्मयोश्च सश्रद्धं साष्टाङ्गं प्रणिपत्य उपस्थितान् विदुषश्च प्रणम्य अद्यतनं व्याख्यानम् आरभ्यते। ह्यस्तने व्याख्याने अस्माभिः विचारितम् आसीत् यत् मध्ये एकः आवान्तरपूर्वपक्षः आगतः आसीत् यत् धातुपर्युदासः प्रत्ययपर्युदासश्च अर्थवत्वं न गमयतः, यतोहि यत्र पर्युदासन्यायेन सादृश्यं गृह्यते तत्र सादृश्य प्रतियोगितावच्छेदक व्यापकीभूत धर्मेण इव सादृश्यं ग्राह्यम्। स च धर्मः अनियोगी वृत्तिरपि भवेत्। तथा च धातु सादृश्यं शब्दस्वरूपे अर्थवत्वेन ग्रहीतुं न शक्यते, यतोहि धातु सादृश्यस्य प्रतियोगी भवति धातु, प्रतियोगितावच्छेदको धर्मः धातुत्वं, तद्व्यापकीभूतः धर्मः अर्थवत्वं न वर्तते, यतोहि तद्व्यापकत्वं नाम तदवन्निष्ठात्यन्ताभावा प्रतियोगित्वं तद्व्यापकत्वं। यथा धूमव्यापकत्वं नाम धूमवन्निष्ठात्यन्ताभावा प्रतियोगित्वं। धूमवान् लक्षण समन्वयः धूमवान् पर्वतः तन्निष्ठात्यन्ताभावः घटो नास्ति पटो नास्ति इति प्रतीति साक्षिकः घटपट प्रतियोगिताको भावः तादृशाभाव प्रतियोगित्वं घटपटादौ अप्रतियोगित्वं बन्धौ वर्तते इति कृत्वा धूमव्यापकत्वं बन्धौ गच्छति। अत्र धातु व्यापकत्वम् अर्थवत्वे वक्तव्यं चेत्
धातुत्व व्यापकत्वम अर्थवत्वे वक्तव्यं चेत् धातुत्व व्यापकत्वं नाम धातुत्ववन्निष्ठात्यन्ताभावा प्रतियोगित्वम् एवञ्च धातुत्ववान् इङ् तन्निष्ठात्यन्ताभावः अर्थवत्वं नास्ति इति प्रतीति साक्षिकः अर्थवत्वाभावः ग्रहीतुं शक्यते। तत् प्रतियोगित्वमेव अर्थवत्वे अस्ति, अप्रतियोगित्वं न वर्तते इति कृत्वा अर्थवत्वं सादृश्य प्रतियोगिता अवच्छेदक धातुत्व व्यापकं न जातम्, अतः तेन धर्मेण सादृश्यं नेतुं न शक्यते। एवमेव प्रत्यय पर्युदासः अपि अर्थवत्वं न गमयति, यतोहि अत्रापि सादृश्यस्य प्रतियोगी वर्तते प्रत्ययः, सादृश्य प्रतियोगितावच्छेदको धर्मः। प्रत्ययत्वं तद्व्यापकत्वं अर्थवत्वे न वर्तते, यतोहि यावकः बालकः इत्यादौ यः कन प्रत्ययः वर्तते स अनर्थकः। प्रकृतेः अर्थवत्वेनैव तस्य अर्थवत्वं, स्वार्थिकस्य कन प्रत्ययस्य स्वकीयः कश्चन अर्थः न वर्तते, स स्वार्थ विषये तु निरर्थक एव। एवञ्च प्रत्ययत्वं तत्रापि अस्ति, किन्तु प्रत्ययत्वाधिकरणः यः कन् प्रत्ययः तन्निष्ठात्यन्ताभावः अर्थवत्वं नास्ति इति प्रतीति साक्षिकः अर्थवत्वाभावः तत्प्रतियोगित्वमेव अर्थवत्वे अस्ति, अप्रतियोगित्वं न वर्तते। एवञ्च अधीते इत्यत्र इङ् धातोः बालकः यावकः इत्यादौ कन् प्रत्ययस्य अनर्थकस्य च दर्शनात् तत्र अधीते इत्यत्र धातुत्वस्य बालकः यावकः इति प्रयोग घटक कन् प्रत्यय प्रत्ययत्वस्य च सत्वेन तत्र अर्थवत्वस्य अभावात् धातुत्व प्रत्ययत्व व्यापकत्वम् अर्थवत्वे वक्तुं न शक्यते, अतः अर्थवत्वेन रूपेण सादृश्यं ग्रहीतुं न शक्यते। किंच एतावत् पर्यन्तं ह्यः व्याख्यानं जातमासीत्। किंच यत्र पर्युदासः भवति तत्र तद् भिन्नः तत्सदृशः अयमर्थः कुतो लभ्यते, तर्हि नैव युक्तमन्य सदृशाधिकरणे ह्यर्थगति इति न्यायेन तद् भिन्न तत्सदृश अयमर्थः लभ्यते पर्युदासस्थले। किन्तु नैव युक्तमन्य सदृशाधिकरणे ह्यर्थगति अयं न्यायः अनित्यः वर्तते। अस्य न्यायस्य अनित्यत्व विज्ञापकं किं, तर्हि आवांतर पूर्वपक्षी वदति यत् औषधेश्च विभक्तौ अप्रथमायाम् इति सूत्रं वर्तते। औषधेश्च विभक्तौ अप्रथमायाम्, अत्र सूत्रे विभक्ति ग्रहणं कृतं वर्तते। तदेव विभक्ति ग्रहणं नैव युक्तमन्य सदृशाधिकरणे ह्यर्थगति इति न्यायस्य अनित्यत्वं कल्पयति। कथम्? अधुना विभक्ति ग्रहणं मास्तु, अप्रथमा इत्यस्य नैव युक्त इति न्यायेन प्रथमा भिन्न प्रथमा सदृशः अयमर्थः। सादृश्यं च विभक्तित्वेन रूपेण ग्रहीतुं शक्यते, यतोहि यत्र यत्र प्रथमात्वं वर्तते पाणिनीय शास्त्रे तत्र तत्र विभक्तित्वम् अस्त्येव सुप्तिङोः विभक्ति संज्ञा विधानात्। अतः विभक्तित्वेन रूपेण सादृश्य ग्रहणे सति विभक्ति इत्यर्थस्य लाभः नैव युक्तमन्य सदृशाधिकरणे ह्यर्थगति इति न्यायेनैव संभवति। तदर्थं विभक्तौ इति पदस्य प्रयोगः औषधेश्च विभक्तौ अप्रथमायाम् इति सूत्रे न कर्तव्यं, कृतं वर्तते,
तदेव व्यर्थीभूय ज्ञापयति यत् नैव युक्तमन्य सदृशाधिकरणे ह्यर्थगति इति न्यायः अनित्यः। अनित्यत्वाच्च औषधेश्च विभक्तौ अप्रथमायाम् इति सूत्रघटक अप्रथमायाम् इत्यस्य केवलं प्रथमा भिन्नायाम् अयमेव अर्थः स्यात्, न तु प्रथमा सदृशायाम्। अयम् अर्थः न सम्भवति। एवञ्च अत्र सादृश्य रूपार्थस्य प्रतीत्यभावात् विभक्तित्वेन रूपेण सादृश्यं ग्रहीतुं न शक्यते, अतः विभक्ति ग्रहणं स्वांसे चरितार्थम्। एवमेव नैव युक्तमन्य सदृशाधिकरणे ह्यर्थगति इति न्यायस्य अनित्यत्व ज्ञापकम् अकर्तरि च कारके संज्ञायाम् इति सूत्र घटकम् कारके इति पदमपि वर्तते। कथं? यदि अयं न्यायः नित्यः स्यात् तर्हि अकर्तरि च संज्ञायाम् एतावत् उच्यमानेपि कारके इत्यर्थस्य लाभः संभवति। कथं? अकर्तरि इत्यत्र लाघवात् पर्युदासः अंगीकार्यः, तेन कर्तृभिन्न कर्तृसदृश अयम् अर्थः अकर्तृपदस्य भवितुमर्हति। तथा च अत्रापि सादृश्यं कारकत्वेन रूपेण ग्रहीतुं शक्यते। तथा च कर्तृभिन्न कर्तृसदृश कारके अर्थे अकर्तरि च कारके संज्ञायाम् इति सूत्रेण प्रत्ययः विधातुं शक्यते। एवञ्च कारके इति पदस्योपादानाभावेपि नैव युक्तमन्य सदृशाधिकरणे ह्यर्थगति इति न्यायेनैव कारक रूपस्य अर्थस्य लाभ संभवात् तदर्थ प्रतिपादनाय अकर्तरि च कारके संज्ञायाम् इति सूत्रे कारके इति पदस्योपादानं नैव कर्तव्यम् भगवता पाणिनिना कृतं वर्तते। तेन अस्य न्यायस्य अनित्यत्वं ज्ञायते। तथा च अस्य न्यायस्य अनित्यत्वात् अर्थवत् इति सूत्रेपि प्रवृत्तिः न भविष्यति। एवञ्च यथा औषधेश्च विभक्तौ अप्रथमायाम् इति सूत्रघटक अप्रथमायाम् इत्यस्य केवलं प्रथमाभिन्नायाम् अयमेव अर्थः जातः, तद्वत् अधातुपदस्यापि धातुभिन्नम् अयमेव अर्थः भविष्यति। अप्रत्ययपदस्य प्रत्ययभिन्नम् अयमेव अर्थः भविष्यति, न तु धातुभिन्न धातुसदृशम् प्रत्ययभिन्न प्रत्ययसदृशम् अयम् अर्थः भवितुं नार्हति। न्यायस्य तत्र अनित्यत्वेन प्रवृत्त्यभावात्। अतः कथञ्चिदपि धातुपर्युदासः प्रत्ययपर्युदासश्च अर्थवत्वं न गमयतः इति आवांतर पूर्वपक्षी शंकां करोति। तदा तस्य समाधानं सिद्धान्तिना स्वयमेव उच्यते यत् अधीते इत्यत्र धातुः अनर्थकः वर्तते इति भवद्भिः वक्तुमपि न शक्यते। अयं वदतो व्याघातः अस्ति। यथा कश्चन पुरुषः वर्तते, स बहु वदति किंतु कथयति मम मुखे जिह्वा नास्ति, तर्हि जिह्वाम् अंतरेण वक्तुं न प्रभवति, किंतु वदतोपि पुंसः मुखे जिह्वासत्वेपि जिह्वायाः निषेधः यथा न भवितुमर्हति तद्वदेव अधीते इत्यत्र इङ् धातुः अनर्थकः इति वक्तुं न शक्यते। परस्परं व्याघातात्, व्याघातो नाम विरोधः। यतोहि धातु संज्ञा कस्य भवति? क्रियावाचकः धातुः, भ्वादिगण पठितः क्रियावाचकः धातुः भवति।
अर्थात ध्वादिगण पठितत्वे सति क्रियावाचकत्वं धातुत्वं। तर्हि इङ् इत्यत्र यदि क्रियावाचकत्वं नास्ति तर्हि तस्य धातुत्वमेव वक्तुं न शक्यते। भवद्भिः धातुत्वम् अस्ति किन्तु अर्थवत्वं नास्ति इति उच्यते, तन्न समीचीनं। धातुत्वम् अस्ति चेत्, धातुत्वम् इत्युक्ते क्रियावाचकत्वं, तर्हि अर्थवत्वम् आगतमेव। अर्थः वर्तते क्रियारूपः अर्थः, तदवत्वं धातौ आगतमेव। अतः अधीते इत्यत्र इङ् धातुः अनर्थकः इति वक्तुमपि न शक्यते। वदतो व्याघातात् परस्पर विरोधाच्च। अतः अधीते इत्यत्र इङ् धातुः सार्थक एव अस्ति। तदुपरि आवान्तर पूर्वपक्षी कथयति यत् मयापि एकं समाधानं प्रदत्तमासीत् यत् अधि इ इत्यत्र यत् अर्थवत्वं वर्तते तदेव अर्थवत्वं इङ् इत्यत्र आरोप्य तस्य धातु संज्ञा अस्माभिः कर्तुं शक्यते। अतः इङि आरोपितम् अर्थवत्वम् अस्ति, न तु वास्तवम् अर्थवत्वं वर्तते। तर्हि अर्थवत्वं नास्ति इत्यत्र इत्यस्य आशयः मम वर्तते यत् वास्तवम् अर्थवत्वं नास्ति, अपितु आरोपितम् अर्थवत्वं तु अस्माभिरपि अङ्गीक्रियत एव। तर्हि सिद्धान्ती वदति यदि आरोपितम् अर्थवत्वं स्वीक्रियते तावतापि अस्माकम् इष्टं सिद्ध्यति। यतोहि शास्त्रस्य प्रवृत्तौ निवृत्तौ वा वास्तवम् अर्थवत्वं न प्रयोजकम्, अपितु वास्तवं कल्पितम् अर्थवत्वं प्रयोजकं वर्तते। केवलं वास्तवम् अर्थवत्वमेव न प्रयोजकम्, अपितु वास्तवं कल्पितम् अर्थवत्वं प्रयोजकम् अस्ति। वास्तवं स्यात् कल्पितं वा स्यात्, तत् उभयमपि शास्त्रस्य प्रवृत्तौ प्रयोजकम् अस्ति। यतोहि अस्माकं धातुपसर्ग विभागः, प्रकृति प्रत्यय विभागः, प्रकृत्यर्थ प्रत्ययार्थ विभागः एषः सर्वोऽपि काल्पनिकः एव वर्तते, न तु वास्तवम्। परमार्थतस्तु वाक्यस्फोट एव अस्माकं वैयाकरणानां मुख्यः सिद्धान्तः। वाक्यस्फोटोति निष्कर्षे तिष्ठतीति मतस्थितिः इति भूषणसारे कारिकायां भट्टोजिदीक्षितेन प्रतिपादितम्, अथ च वाक्यपदीयेपि अस्ति। तर्हि वाक्यस्फोटोति निष्कर्षे तिष्ठतीति मतस्थितिः। मतस्थितिः इत्युक्ते इति अस्माकं सिद्धान्तः। कदा अतिनिष्कर्षे, यदा कस्य वाचकत्वं, प्रकृतेः वाचकत्वं, प्रत्ययस्य वा वाचकत्वं, कस्य वाचकत्वम् इति निष्कर्षे क्रियमाणे वाक्यस्फोटः एव मुख्यः वाचकः वर्तते इति वैयाकरणानां सिद्धान्तः। तर्हि वाक्यस्फोटातिरिक्तस्य सर्वस्यापि प्रकृति प्रत्यय विभागस्य, धातुपसर्ग विभागस्य, धात्वर्थस्य, प्रत्ययार्थस्य वा कल्पितत्वमेव वर्तते। अतः भवद्भिः इङ् इत्यस्य क्रियावाचकत्वं कल्पितमस्ति इति उच्यते, तावतापि अस्माकम् इष्टं सिद्ध्यत्येव। यतोहि सिद्धान्ते अस्माभिः धातोः अर्थवाचकत्वं कल्पितमेव आरोपितमेव स्वीकृतं वर्तते, न तु वास्तवम्। परमार्थतः अर्थवाचकत्वं तु वाक्यस्फोटस्य पदस्फोटस्य वा एव वर्तते। यतोहि परमार्थत्वं नाम किं? तर्हि लोके अर्थविषयक बोधजनकत्वं परमार्थत्वं।
लोके अर्थ विषयक बोधजनकत्वं परमार्थत्वं। तर्हि लोके अर्थ विषयक बोधजनकत्वं वाक्यस्य अखंड पदस्य वा भवति, न तु प्रकृतेः प्रत्ययस्य वा। लोके अर्थ विषयक बोधजनकत्वं न भवति। वृद्ध व्यवहारेण अस्माकं प्रथमतः शक्तिग्रहः वाक्ये एव जायते, पश्चात् अवापोद्वापाभ्यां तत्तत् वाक्य घटकानां तत्तत् पदानां शक्तिग्रहः। अतः वाक्य स्फोटस्यैव वृद्ध व्यवहार, वाक्य स्फोटे एव वृद्ध व्यवहार शक्तिग्राहक शिरोमणि वृद्ध व्यवहारेण वाक्यार्थ निरूपितायाः शक्तेः ग्रहात् वाक्य स्फोट एव अस्माकं मुख्यः वर्तते, अथवा अखंड पदस्फोटः। तदतिरिक्तः सर्वोऽपि विभागः, प्रकृति प्रत्यय विभागः, तत्तदर्थ विभागः काल्पनिक एव अस्ति। तर्हि उच्यते यदि वाक्य स्फोट एव मुख्यः वर्तते तर्हि सिद्धांत कौमुदी अधीयते, काशिका ग्रंथः अधीयते। अधुना भवति इत्यत्र भू धातुः लट् प्रत्ययः, तस्य स्थाने तिवादेशः विकरण प्रत्ययः सप् गुणे अवादेशे कृते भवति इति रूपं सिद्ध। अन्ते उच्यते एतत् सर्वं असत्यं वर्तते, एतत् सर्वं मिथ्या अस्ति। अत्र न काचित् भवति इत्यत्र न काचित् प्रकृतिः वर्तते, न कश्चन प्रत्ययः, अपितु इदम् अखण्डमेव पदं वर्तते। पदेन वर्णाः विद्यन्ते, वाक्यस्वव्यवान च वाक्यात् पदानाम् अत्यन्तं प्रविवेको न कश्चन। तर्हि एतावत् वर्षपर्यन्तं गुरुचरणैः यत् पाठितं तत् असत्यमेव। तर्हि असत्ये अस्माकं कथं प्रवृत्तिः गुरुचरणैः कारिता? असत्य यथा शुक्तौ इदं रजतम्, तर्हि शुक्तौ यद् यत् रजतम् अभात् तत् रजतं मिथ्या वर्तते। तर्हि मिथ्याभूते अर्थे रजतार्थिनः प्रवृत्ति दृश्यते। यदा स जानाति नेदं रजतं, तस्य प्रथमतः शुक्तौ इदं रजतम् इति ज्ञानं जातं, पश्चात् नेदं रजतम् इति ज्ञानं जातं। तर्हि रजतार्थिनः मिथ्याभूते रजते प्रवृत्तिः न दृश्यते। तर्हि अत्रापि अस्माभिः प्रक्रिया अधीता। तदनन्तरम् अखंड पदस्फोटः, अखंड वाक्य स्फोटो वा परमार्थतः सत्यं वर्तते। तदतिरिक्तं सर्वं कल्पितमेव अस्ति। कल्पितम् इत्युक्ते मिथ्या, आरोपितम् अस्ति। तर्हि तत्र प्रवृत्तिः कथं स्यात्? पुनश्च तस्य कः उपयोगः? तर्हि उच्यते अस्ति उपयोगः। यद्यपि प्रकृति प्रत्यय विभागः, तत्तदर्थ विभागः, धातूपसर्ग विभागः सर्वोपि कल्पित एव, तथापि तस्य उपयोगः अस्ति। कः उपयोगः? तर्हि उच्यते भर्तृहरिणा उक्तम्, उपायाः शिक्षमाणानां बालानां चोपलालना असत्ये वर्तमनि स्थित्वा ततः सत्यं समीहते। उपायाः शिक्षमाणानां बालानां चोपलालना असत्ये वर्तमनि स्थित्वा ततः सत्यं समीहते। शिक्षमाणानां बालानां कृते उपायाः उपलालनाः भवन्ति। यथा कश्चन छात्रः वर्तते, स अत्यन्तं लघुः, उत्तम महोदयः तं छात्रं पाठयितुं गच्छति। तदा कथयति यत् रूप्यकद्वयेन एकशतकं वस्तु लभ्यते अथवा शर्करा लभ्यते। तर्हि रूप्यक चतुष्टयेन कियद् वस्तु लभ्यते?
कियद्वा शर्करा लभ्यते। तदानीं स छात्रः उत्तम महोदयं पृच्छेत् यत् अधुना शर्करा तु प्रतिशतकं 45 रूप्यकैः लभ्यते, न तु रूप्यकद्वयेन। तर्हि एतत् असत्यं किमर्थं भवान् मां पाठयति? तदा वस्तुतः उत्तम महोदयस्य कुत्र तात्पर्यं वर्तते? शर्करायाः वास्तवं यद् मूल्यं तद् ज्ञापने न तात्पर्यं वर्तते, अपितु जोड़ गणिते गणिते उच्यते खलु जोड़ घटाओ गुणा भाग। उत्तम जी, आं महोदय श्रूयते। गणित गणित शास्त्रे तद् उच्यते खलु आम् जोड़ घटाओ गुणा भाग उच्यते खलु। आमाम् तर्हि तत् जोड़ इत्यस्य ज्ञानं गुणकम इत्यस्य वा ज्ञानं कारयितुमेव उत्तम महोदयानां प्रवृत्तिः, न तु वस्तुनः वास्तव मूल्य ज्ञापने। यदि स छात्रः वस्तुनः वास्तवं मूल्यम् एव जानीयात् तदा गणितशास्त्रस्य तस्य ज्ञानं न भवति। यतोहि गणितशास्त्रस्यापि या प्रक्रिया भवति सा प्रक्रिया कल्पिता एव भवति। राम 2 घंटे में 4 किलोमीटर जाता है तो 4 घंटे में कितना किलोमीटर जाएगा? नास्ति तत् रामः न गच्छति न वा आगच्छति, एतत् सर्वं किमपि नास्ति, तत् कल्पितमेव वर्तते। तथापि कल्पितमपि अर्थं ज्ञात्वा एकस्मिन् काले स महान् अभियन्ता भवति। प्रारंभे एव स वदेत् एतत् सर्वं तु असत्यं वर्तते, तर्हि असत्य ज्ञानेन अस्माकं किं तात्पर्यं, कः लाभः स्यात्स्यति? तर्हि स अभियन्ता भवितुं नार्हति। तद्वदेव यदि प्रक्रियायाः ज्ञानं न स्यात् तर्हि परमार्थतः स्फोटस्य अपि ज्ञानं न संभवति। यद्यपि प्रक्रिया ज्ञानं मिथ्याभूतं, प्रक्रिया ज्ञानं मिथ्याभूतं सदपि परमार्थतः स्फोट ज्ञाने उपकारी भवत्येव। अतः स्फोट ज्ञानार्थं प्रक्रिया ज्ञानम् अपेक्षते इति कृत्वा अधुना प्रक्रियायाः वैयर्थ्यं न वर्तते इति पूर्वार्धस्य अर्थः। उपायाः शिक्षमाणानां बालानां चोपलालना असत्ये वर्तमनि स्थित्वा ततः सत्यं समीहते। असत्ये वर्तमनि स्थित्वा ततः सत्यं समीहते। इदानीं केचन अत्र अद्वैत वेदान्तस्य विद्वांसः स्युः। असत्ये वर्तमनि स्थित्वा ततः सत्यं समीहते। एकमेवा द्वितीयं ब्रह्म, ब्रह्मातिरिक्तस्य सर्वस्यापि वस्तुनः अनित्यत्वं श्रुत्या बोध्यते, नेह नानास्ति किंचन। नेह नानास्ति किंचन अनया श्रुत्या ब्रह्मातिरिक्तस्य सर्वस्यापि वस्तुजातस्य अनित्यत्वं बोध्यते। तर्हि ब्रह्मैव सत्यं वर्तते, ब्रह्म व्यतिरिक्तं सर्वमपि वस्तु मिथ्याभूतं वर्तते, मिथ्या वर्तते। वेदांत शास्त्रे यत् मिथ्यात्वं वर्तते तस्यापि मिथ्यात्वम् अस्ति। यतोहि मिथ्यात्वस्य सत्यत्वे पुनः अद्वैतः हानि स्यात्। अतः यत् मिथ्यात्वं वर्तते तस्यापि मिथ्यात्वम् अस्ति। एवंच ब्रह्म प्रतिपादिका या श्रुतिः वर्तते सा श्रुति अपि अनित्या। तर्हि तत्त्वमसि, नेह नानास्ति किंचन इत्यादयः याः श्रुतयः वर्तन्ते ताः श्रुतयः ब्रह्मणः स्वरूपं प्रतिपादयन्ति। सत्यं ज्ञानमनन्तं ब्रह्म। तर्हि तत्त्वमसि इति श्रुतिवाक्येन यदा
अपरोक्ष ज्ञानं भवति तदा एव साक्षात्कारः। येन केनापि प्रकारेण अपरोक्ष ज्ञानं भवति तदा न ब्रह्म साक्षात्कारः। तर्हि अधुना ब्रह्मणः स्वरूप प्रतिपादिकाया श्रुति वर्तते, सा श्रुति अपि मिथ्या अस्ति। किंतु मिथ्या भूता अपि श्रुति परमार्थतः त्रिकालाबाध्यं ब्रह्म बोधयति। यदि प्रथमतः एव इयं श्रुति अनित्या वर्तते, असत्या वर्तते, अतः श्रुत्यर्थ ज्ञाने प्रवृत्तिरेव न स्यात्, तर्हि तस्य पुंसः ब्रह्म साक्षात्कारोऽपि न भवति। अतः असत्ये वर्तमनि स्थित्वा, वर्तम इत्युक्ते मार्गः, उपायः, असत्ये वर्तमनि स्थित्वा ततः सत्यं समीहते। अधुना उपायः यदि असत्यं वर्तते, मिथ्याभूतः अस्ति, तर्हि मिथ्याभूतेन उपायेनापि परमार्थतः सत्यस्य ज्ञानम् अस्माभिः कर्तुं शक्यते। अतः धातुपसर्ग विभागस्य कल्पितत्वेपि न तज् ज्ञानस्य वैयर्थ्यापत्तिः। प्रकृति प्रत्यय विभागस्य प्रकृत्यर्थ प्रत्ययार्थ विभागस्य च कल्पितत्वेपि न तज् ज्ञानस्य वैयर्थ्यापत्तिः। यतो हि तज् ज्ञानं स्फोट साक्षात्कारे उपकारी भवत्येव श्रुतिवाक्यवत्। अतः यदि इङ् इत्यत्र धातुत्वम् आरोपितं वर्तते तर्हि अस्तु, इङ् इत्यत्र यदि अर्थवत्वम् आरोपितम् अस्ति तर्हि आरोपितार्थवत्वेनैव अस्माकम् इष्टं सिद्ध्यति। अतः धातुपर्युदासः अर्थवत्वं गमयति। यदि तत्र धातुत्वं न स्यात्, पूर्वपक्षी वदेति यत् क्रियावाचकत्वं नास्ति चेत् धातुत्वमपि न स्वीक्रियते, तर्हि धातुत्वं न स्यात्, तर्हि अधिजगे, अध्यगिष्ट इत्यादौ दुर्वचनं न स्यात्। लुङ् लङ् लृङ् षडुदात्तः इति सूत्रेण अडागमः न स्यात्। अतः अडागम संपादनार्थं दुर्वचन सिद्ध्यर्थं च अधिजगे इत्यत्र दुर्वचन सिद्ध्यर्थं, अध्यगिष्ट इत्यादौ अडागम सिद्ध्यर्थं च तस्य नूनमेव धातुत्वं वक्तव्यं। धातुत्वम् उच्यते चेत् क्रियावाचकत्वं वास्तवं स्वीक्रियताम्, आरोपितं वा स्वीक्रियताम्, तद् अस्ति चेत् धातुपर्युदासः अर्थवत्वं बोधयितुं शक्नोति। तदुपरि पूर्वपक्षी वदेत् एतत्तु भवद्भिः स्वप्रक्रियाबलेन आरोपितम् अर्थवत्वमस्ति, ततोपि अस्माकम् इष्टं सिद्ध्यति इति स्वप्रक्रियाबलेन भवद्भिः बोधितं। किन्तु अस्माकं परम प्रामाणिकाः भाष्यकाराः वर्तन्ते। भाष्यकारैः कंठरवेन क्वचिदपि इङ् इत्यत्र इङ् धातुः, अधीते इत्यत्र इङ् धातुः अर्थवान् इति नोक्तं वर्तते। अतः भाष्यकारैः नोक्तं, तर्हि अस्माभिरपि न स्वीकरिष्यते इति पूर्वपक्षी वदति। तदा सिद्धान्ती कथयति यत् पस्पसायां भगवता भाष्यकृता कंठरवेणापि उक्तं वर्तते यत् अधीते इत्यत्र इङ् धातुः अर्थवान् अस्ति। अर्थवन्तो वर्णाः किमपि उच्यते? हरि ओम् आचार्य, इङ् धातोः इङ् इत्यस्य धातु संज्ञा यदि न भविष्यति चेत् तदधीते वेदवा इति सूत्रघटक अधीते इति पदस्यापि अनुपपत्तिः भविष्यति। तत्र तु सौत्रत्वात् वक्तुं शक्यते, तत्र सौत्रत्वात् वक्तुं शक्यते।
किंतु इदानीं लोके यः प्रयोगः नाम सौत्रत्वात् तिङाम् उत्पत्तिः। सौत्रत्वात् धातुत्वाभावेपि तिङः उत्पत्तिः। तत्र सौत्रत्वात् वक्तुं शक्यते, किंतु यत्र सूत्रत्वं न वर्तते लोके अधिजगे अध्यगिष्ट तत्र दोषः अस्ति, सदोषः सिद्धान्तिना उद्भावित एव। अधुना भाष्यकारः नोक्तवान् अस्ति अधीते इत्यत्र इङः अर्थवत्वम् इति प्रश्ने कृते सति सिद्धान्ती वदति महाभाष्ये पश्पसायां प्रत्याहाराह्निके अर्थवन्तः वर्णाः इति प्रघट्यके अध्येति अधीते इत्यत्र इकारः अर्थवान् अस्ति इति कंठरवेणैव भगवता भाष्यकृता उक्तम्। अतः भवद्भिः सिद्धान्तिभिरेव स्वप्रक्रियानुसारेण अधीते इत्यत्र इङः अर्थवत्वम् उच्यते, भाष्यकारैः नोक्तमस्ति इति भवद्भिः वक्तुं न शक्यते। भाष्यकारैरपि पस्पसायां प्रत्याहाराह्निके अर्थवन्तो वर्णाः इति प्रघट्यके अध्येति अधीते इत्यत्र इकारः इण् धातु बोध्यः इकारः इङ् बोध्यः इकारः अर्थवान् अस्ति इति कंठरवेण उक्तम्। अतः अत्र अर्थवत्वम् अस्ति, तस्मात् धातु पर्युदासः अर्थवत्वं बोधयति। द्वितीयः पूर्वपक्षः कृतः आसीत् यत् प्रत्यय पर्युदासः अर्थवत्वं न वर्तते, प्रत्यय पर्युदासः अर्थवत्वं न गमयति, अनर्थकस्य यावकः बालकः इत्यादौ अनर्थकस्य प्रत्ययस्य सत्वात्। अधुना सिद्धान्ती तस्यापि निराकरणं करोति यत् यावकः इत्यत्र कनः अपि अर्थवत्वं वर्तते एव, यतोहि स्वार्थिकानां प्रत्ययानां प्रकृतेः अर्थवत्वेनैव अर्थवत्वं स्वीक्रियते। स्वार्थिकानां प्रत्ययानां प्रकृतेः अर्थेनैव अर्थवत्वं स्वीक्रियते। तर्हि यावकः इत्यत्र कन् प्रत्ययः स्वार्थिकः, तस्य स्वकीयः अर्थः न वर्तते, किन्तु याव इति प्रकृतेस्तु अर्थः अस्त्येव। अतः प्रकृतेः अर्थेनैव कन् प्रत्ययः अपि अर्थवान् भविष्यति। तस्मात् कनि प्रत्ययत्वमस्ति चेत् अर्थवत्वमपि अस्त्येव। यदि पूर्वपक्षी वदेत् यत् धातु विषये तु भवद्भिः तथा उक्तं यत् भाष्यकारैः कंठरवेणैव अधीते इत्यत्र इङः अर्थवत्वम् उक्तं वर्तते, किन्तु स्वार्थिक प्रत्यय विषये तादृशं किंचित् भाष्यं प्रमाणतया नोपलभ्यते। अतः स्वार्थिक प्रत्ययानाम् अर्थवत्वं नैव स्वीक्रियते। तत्र सिद्धान्ती वदति यत् वस्तुतः स्वार्थिक प्रत्ययानामपि प्रकृतेः अर्थेन अर्थवत्वम् इति या कल्पना अस्माभिः कृता सा कल्पना न अस्मदीया, अपितु सूत्रकार भाष्यकारादीनां सम्मता वर्तते सा कल्पना। अतएव भगवता भाष्यकृता द्वितीय तृतीय चतुर्थ तुर्यान्यन्यतरस्याम् इति सूत्रे पूर्णात् स्वार्थे विहितस्य अनप्रत्ययस्य पूर्णार्थकत्वं भाष्यकारैः उक्तम्। यदि अत्यंत स्वार्थिक प्रत्ययानां प्रकृतेः अर्थेन अर्थवत्वं भाष्यकारस्य न अभिप्रेतं स्यात्, तर्हि द्वितीय तृतीय चतुर्थ तुर्यान्यन्यतरस्याम् इति सूत्रस्थं भाष्यम् असंगतं स्यात्। अतः भाष्य प्रामाण्यात् अत्यंत स्वार्थिक प्रत्ययस्यापि अर्थवत्वं स्वीक्रियते। किंच
भगवान पाणिनिः अपि स्वार्थिक प्रत्यये अर्थवत्वं स्वीकरोत्येव। अतएव प्रत्यय इति महासंज्ञां करोति। प्रत्यय इति महासंज्ञाकरणं किमर्थं? तर्हि अनवर्थता विज्ञानार्थं। प्रत्येति अर्थान् बोधयति यः स प्रत्ययः। यः अर्थबोधकः भवति स एव प्रत्ययः। इति प्रत्यय इति महासंज्ञां कुर्वतः भगवतः पाणिनेः आशयः। एवञ्च स्वार्थिक प्रत्यये यदि अर्थबोधकत्वं न स्यात् तर्हि तस्य प्रत्यय संज्ञा एव न स्यात्। एवञ्च प्रत्ययत्वम् अस्ति अर्थबोधकत्वं नास्ति इति परस्परं व्याहतं स्यात्। अतः प्रत्यय इति महतीं संज्ञां कुर्वतः भगवतः पाणिनेः अपि स्वार्थिके प्रत्यये अर्थवत्वं चिकीर्षितमेव। तस्मात् प्रत्यय पर्युदासः अपि अर्थवत्वं बोधयति गमयति। तृतीयः दोषः दत्तः आसीत् यत् नैव युक्तमन्य सदृशाधिकरणे ह्यर्थगति इति न्यायेन अर्थवत् सूत्रे धातु पर्युदास स्वीकारेपि धातु पर्युदासेन तत् धातु भिन्न धातु सदृश रूपस्य अर्थस्य लाभः न संभवति। नैव युक्तमन्य सदृशाधिकरणे ह्यर्थगति इति न्यायस्य अनित्यत्वात् इति तृतीयः पक्षः पूर्वपक्षिणा उपस्थापितः आसीत्। तत्र सिद्धान्ती वदति यत् काचित् परिभाषा कश्चन न्यायः अनित्यः इत्यस्य किं तात्पर्यम्? यदि न्यायः अनित्यः इत्यस्य अर्थः स्यात् न्यायः न प्रवर्तते तर्हि सर्वत्र न्यायस्य अप्रवर्तनात् न्यायस्य निर्विषयत्वापत्तिः। अतः न्यायः अनित्यः इत्यस्य न्यायः न प्रवर्तते, परिभाषा अनित्या इत्यस्य परिभाषा न प्रवर्तते, अयम् अर्थः वक्तुं न शक्यते। यतोहि न्यायः अनित्यः इत्यस्य यदि न्यायः न प्रवर्तते अयम् अर्थः क्रियते तदा न्यायस्य निर्विषयत्वापत्तिः। परिभाषा अनित्या इत्यस्य यदि परिभाषा न प्रवर्तते अयम् अर्थः क्रियते तर्हि परिभाषा शास्त्रस्य आरंभ एव व्यर्थस्य परिभाषायाः निर्विषयत्वात्। तस्मात् न्यायः अनित्यः, परिभाषा अनित्या, नियमः अनित्यः इत्यस्य किं तात्पर्यं भवति? इष्टस्थले प्रवृत्तिः, अनिष्टस्थले अप्रवृत्तिः। तर्हि इदानीं नैव युक्तमन्य सदृशाधिकरणे ह्यर्थगति इति न्यायः अनित्यः इत्यस्य अर्थः स्यात् अयं न्यायः इष्टस्थले प्रवर्तते, अनिष्टस्थले न प्रवर्तते। एवञ्च अर्थवद धातुर प्रत्ययः प्रातिपदिकम् इति सूत्रम् अस्य न्यायस्य इष्टस्थलम् एव वर्तते। अतः इष्टस्थले न्यायस्य प्रवृत्तिः भविष्यत्येव भवति। तदा धातु पर्युदा अधातु इति पदस्य धातु भिन्नः धातु सदृशः अयम् अर्थः भवितुम् अर्हति। अप्रत्यय इति शब्दस्य प्रत्यय भिन्नः प्रत्यय सदृशः अयम् अर्थः भवितुम् अर्हति। तथा च अत्र अर्थवत्वेन सादृश्यं नेतुं शक्यते इति कृत्वा धातु पर्युदासः प्रत्यय पर्युदासः अर्थवत्वं गमयति। यदि च भवतां पुनश्च अकर्तृचकारके संज्ञायाम् औषधेश्च विभक्तौ अप्रथमायाम् इदम् अस्य न्यायस्य इष्टस्थलं न वर्तते, अतः अत्र न्यायस्य न प्रवृत्तिः। अतएव भगवता पाणिनिना
औषधेश्च विभक्तौ अप्रथमायाम इति सूत्रे विभक्ति पदस्योपादानम अकर्तृचकारके संज्ञायाम इति सूत्रे कारक पदस्योपादानम कृतं वर्तते। तर्हि पूर्व पक्षी कथयति यत् न प्रवर्तते तदर्थं न्यायस्य अनित्यत्वं ज्ञापनीयं खलु। इदानीं भवद्भिः औषधेश्च विभक्तौ अप्रथमायाम् अकर्तरिचकारके संज्ञायाम् इदं स्थलम् अस्य न्यायस्य इष्टस्थलं नास्ति, अतः इष्टस्थले एव न्यायः प्रवर्तते, अनिष्टस्थले न प्रवर्तते। तर्हि अयम् अर्थः कस्य अस्ति? न्यायः अनित्यः इत्यस्य वर्तते। तर्हि अधुना भवतां सिद्धान्ति नान्यये नैव युक्तमन्य सदृशाधिकरणे हि अर्थगति इति न्यायस्य अनित्यत्व ज्ञापकं किम्? तर्हि उच्यते सिद्धान्तिना अस्य न्यायस्य अनित्यत्वे भाष्यकार सम्मत किंचित अपूर्वं प्रयोजनं नास्ति, अतः अस्य न्यायस्य अनित्यत्वं न कल्पनीयम्। अस्तु, तुष्यतु दुर्जन न्यायेन कथंचित अस्य न्यायस्य अनित्यत्वमेव कल्पनीयमस्ति चेत् अर्थवत् सूत्रे अर्थवत् ग्रहणमेव अस्य न्यायस्य नैव युक्तमन्य सदृशाधिकरणे ह्यर्थगति इति न्यायस्य अनित्यत्व ज्ञापकम्। अतः पूर्वम् अस्माभिः विचारितम् आसीत्, अतः हे त्रपो इति न्यायेन अर्थवत् सूत्रेव अर्थवत् पदस्य उपादानं कृतं, तस्य उत्तरत्र आवश्यकत्वेपि नैव युक्तमन्य सदृशाधिकरणे ह्यर्थगति इति न्यायस्य अनित्यत्व ज्ञापनार्थम् अर्थवत् सूत्रे एव अर्थवत् पदस्य उपादानं कृतं वर्तते। तस्य फलमस्ति औषधेश्च विभक्तौ अप्रथमायाम् अकर्तरिचकारके संज्ञायाम् इत्यनयोः सूत्रयोः क्रमशः विभक्ति पदस्य कारक पदस्य च वैयर्थ्यं न भवति। अतः धातु पर्युदासः प्रत्यय पर्युदासः अर्थवत्वं गमयति। एतावता प्रबन्धेन अर्थवत् पदस्य सार्थक्यं प्रयोजनं च सिद्धान्तिना प्रतिपादितं। तदुपरि पूर्वपक्षी वदति यत् अत्र कीदृशम् अर्थवत्वं भवतां विवक्षितं वर्तते। वृत्तिमत्वरूपम् अर्थवत्वम् अथवा अर्थ विषयक बोधजनकत्व प्रकारक तात्पर्य विशेष्यत्व रूपम् अर्थवत्वम्। अर्थवत् ग्रहणे नानर्थकस्य ग्रहणम् इत्यत्रापि अर्थवत्वम् अस्ति। आगम समभिव्यहारे आगम विशिष्टस्यैव अर्थवत्वम् अत्रापि अर्थवत्वं वर्तते। अर्थवत् सूत्रेपि अर्थवत्वम् अस्ति। तर्हि अर्थवत्वं कीदृशं विवक्षितम्? अर्थ विषयक बोधजनकत्व प्रकारक तात्पर्य विशेष्यत्व रूपम् अर्थवत्वम्। यदि एतादृशम् अर्थवत्वं विवक्षितं स्यात् तर्हि अधुना अर्थवत् इति पदस्योपादाने सत्यपि धनं वनम् इत्यादौ प्रत्येकं वर्णस्य 10 दाडिमानि षडपूपाः इति समुदायस्य च प्रातिपदिक संज्ञायाः आपत्तिः तदवस्था। यतोहि कस्यचित् एवं तात्पर्यं वर्तते यत् धनं वनम् इत्यादौ प्रत्येकं वर्णः अर्थ विषयकं बोधं जनयेत् अथवा जनयतु, तदा अर्थ विषयक बोधजनकत्व प्रकारक तात्पर्य विशेष्यत्वं तत्र आगतम्। अतः तत्र अर्थवत्वं वर्तते। एवंच अर्थवत् पदोपादानेपि धनं वनम् इत्यादौ प्रतिवर्णस्य प्रातिपदिक संज्ञायाः आपत्तिः वारयितुं न शक्यते। तस्मात् इदं निश्चेतव्यं यत् अत्र कीदृशम् अर्थवत्वं विवक्षितम्। तदानीम् आरंभे प्रत्यय पर्युदासेन इह सूत्रे वृत्तिमत्व रूपम् अर्थवत्वं विवक्षितं वर्तते। अस्मात् सूत्रात् यदा उत्तर सूत्रे अर्थवत् इति पदस्य अनुवृत्तिः गच्छति तत्र
अर्थवत्वं वृत्तिमत्व रूपम अर्थवत्वं न विवक्षितं वर्तते। कथं? तर्हि कृत्तद्धितान्तं चैव अर्थवत् न केवलाः कृतस्तद्धिता वा। यदि उत्तर सूत्रेपि वृत्तिमत्व रूपम अर्थवत्वमेव विवक्षितं स्यात् तर्हि कृत्तद्धितान्तं चैव अर्थवत् अर्थात कृदन्तं तद्धितान्तम् एव अर्थवत् भवति, न केवलाः कृतस्तद्धिता वा। केवलः कृत् प्रत्ययः तद्धित प्रत्ययो वा अर्थवान् नास्ति इति सुप्तिङन्तं पदम् इति सूत्र भाष्ये भगवता भाष्यकृता उक्तम्। इदानीं वृत्तिमत्व रूपम् अर्थवत्वं प्रत्ययत्वावच्छेदेन अस्ति, अतएव अर्थवत् सूत्रे प्रत्यय पर्युदासः भवद्भिः प्रत्यय पर्युदासः वर्तते इति भवद्भिः समर्थितम्। तर्हि कृति तद्धिते वा वृत्तिमत्व रूपम् अर्थवत्वं तु अस्त्येव। यतो हि कर्तरि कृत् कर्तरि अर्थे कृत् प्रत्ययस्य विधानात् कर्तृर्थ निरूपित शक्तिमत्वं कृत् प्रत्यये अस्त्येव। एवमेव तस्यापत्यम् अपत्यादिषु अर्थेषु तद्धित संज्ञक प्रत्ययानां विधानात् वृत्तिमत्व रूपम् अर्थवत्वम् अस्त्येव। तथा च न केवलाः कृतस्तद्धिता वा इति भगवतः भाष्यकारस्य कथनम् असंगतं स्यात्। तस्मात् उत्तर सूत्रे अर्थवत्वं वृत्तिमत्व रूपम् अर्थवत्वं न विवक्षितम्, अपितु शब्दाधिकारमाश्रित्य तत्र प्रशंसायां मतु प्रत्ययं स्वीकृत्य लौकिक प्रयोगे एकार्थी भावेन लौकिक प्रयोगे प्रसिद्धत्व रूपमेव अर्थवत्वं विवक्षितमस्ति। एवंच केवले कृति तद्धिते वा एकार्थी भावेन लौकिक प्रयोगे प्रसिद्धत्व रूपम अर्थवत्वं नास्ति। अतः यदा एतादृशम् अर्थवत्वं गृह्यते तदा सुप्तिङन्तं पदम् इति सूत्रस्य भाष्यमपि संगच्छते इति भट्टोजिदीक्षित मतम्। अत्र उत्तर सूत्रे यत् अर्थवत्वम् अस्ति एकार्थी भावेन लोके प्रयोगे प्रसिद्धत्व रूपम् अर्थवत्वं, पूर्व सूत्रे वृत्तिमत्व रूपम् अर्थवत्वं, तस्य विवरणम् अग्रे अस्माभिः करिष्यते। अत्र नवीनानां नागेश भट्टानां किंचित भिन्नं मतं वर्तते। तेषाम् आशयः यदि पूर्व सूत्रे वृत्तिमत्व रूपं अर्थवत् सूत्रे अर्थवत्वं नाम भिन्नमस्ति, वृत्तिमत्वमस्ति, परन्तु कृत्तदित समासस्य सूत्रे तदेव पदं गत्वा तस्य अन्यः अर्थः भवति। अत्र किमपि प्रमाणमस्ति वा? नाम भाष्यकारवचनं वा किमपि प्रमाणं कुत्रापि अस्ति वा? तद् एकमेव पदम् एकस्मिन् सूत्रे यदर्थं कथयति तमेव अर्थं न कथयति, अन्यद् भिन्नं किमपि कथयति। अत्र किमपि प्रमाणम् अस्ति। अधुना अन्यत्र उदाहरणं ददाति चेत् तदेव बोधयामि। अधुना अर्थवत् इति पदं कृत्तद्धित समासाश्च इति सूत्रे गच्छति। इत्युक्ते अधिक्रियते स्वरितेनाधिकारः। अर्थवत् पदे स्वरितत्वं प्रतिज्ञाय तस्य अनुवृत्तिः अधिकारो वा उत्तर सूत्रे भवति। अधिकारः द्विविधः, शब्दाधिकारः अर्थाधिकारश्च। अधिकारः द्विविधः भवति, शब्दाधिकारः अर्थाधिकारश्च। शब्दाधिकारः इत्युक्ते यस्मात् सूत्रात् सशब्दः अधिक्रियते तस्मिन् सूत्रे तस्य शब्दस्य भिन्नः अर्थः। यत्र अधिक्रियते तत्र च तस्यैव पदस्य भिन्नः अर्थः इति शब्दाधिकारः। अर्थाधिकारः इत्यस्य यस्मात् सूत्रात् यस्य पदस्य अर्थः यस्य पदस्य अनुवृत्तिः भवति तस्य पदस्य यः अर्थः स एव अर्थः
यत्र अधिकारः गच्छति तस्मिन् सूत्रेपि स एव अर्थः भवति इति शब्द अर्थाधिकारः इत्यस्य अर्थः। अर्थात शब्दाधिकार इत्यस्य तात्पर्यं भवति केवलम् अर्थ विनिर्मुक्तस्य शब्दस्य अधिकारः। अर्थाधिकारः इत्यस्य अर्थः भवति अर्थ विशिष्टस्य शब्दस्य अधिकारः। प्रयोजनवशात् शब्दाधिकार पक्षे अर्थम अविवक्षित्वा केवलं शब्दस्य अधिकारः क्रियते। अर्थाधिकार पक्षे च अर्थस्य विवक्षां कृत्वा अर्थ विशिष्टस्य शब्दस्य अधिकारः। अत्र प्रकृतस्थले एव पश्यन्तु। अर्थवत् सूत्रे अर्थवत् इति पदस्य अर्थः वर्तते वृत्तिमत्वम्, किन्तु उत्तरसूत्रे तस्य पदस्य अधिक्रियमान अर्थवत् पदस्य अर्थः वर्तते एकार्थी भावेन लौकिके प्रयोगे प्रसिद्धत्व रूपम अर्थवत्वम्। तर्हि अर्थवत् सूत्रे अर्थवत् पदस्य भिन्नः अर्थः, अधिक्रियमाण उत्तर सूत्रे अधिक्रियमाण अर्थवत् शब्दस्य भिन्नः अर्थः अयं शब्दाधिकार पक्षे। इदानीं भवतां प्रश्नः यत् शब्दाधिकार अर्थाधिकारयोः किमस्ति प्रमाणं? तर्हि उच्यते शब्दाधिकार अर्थाधिकारयोः प्रमाणम् अस्ति। किं? भाष्यमपि प्रमाणं वर्तते, एवंच लोकः अपि प्रमाणम् अस्ति। तद् यथा सप्तमी पंचमी कारक मध्ये इति सूत्रमस्ति। सप्तमी पंचमी कारक मध्ये अन्यत्र कारक शब्दस्य, अत्रापि कारक शब्दः वर्तते, कारके इति सूत्रेपि कारक शब्दः अस्ति। तर्हि कारक इति सूत्रे कारक शब्दस्य प्राचीननये क्रियान्वयित्व रूपः अर्थः स्वीक्रियते, नवीननये क्रियाजनकत्व रूपः अर्थः स्वीक्रियते। किन्तु उभयेषाम् आचार्याणां नये सप्तमी पंचम्यौ कारक मध्ये अत्र कारक शब्दस्य अर्थः शक्तिः स्वीक्रियते। शक्तिद्वय मध्ये, कारक मध्ये इत्युक्ते शक्तिद्वय मध्ये अयम् अर्थः स्वीक्रियते। तर्हि कारक पदं तु क्री धातोः णबुल प्रत्ययेन निष्पन्नः कारक शब्दः एक एव। एकत्र तस्य शक्तिमत् अर्थः भवति, अपरत्र तस्य शक्तिः अर्थः भवति। कथं? तर्हि एको ही शक्तिमत् शब्दः एको ही शब्दः अनेकार्थः एको ही शब्दः अनेकार्थकाः भवन्ति इति तु दृश्यते लोके अपि। अधुना सत्यम्, अधुना कारक शब्दस्य अनेकार्थकत्वं न वर्तते। कारक शब्दः एकार्थक एव। कारक शब्दस्य अनेकार्थकत्वं न वर्तते। अतएव भूषण कारिकायाम् आश्रयोरब्धिरुद्देश्यः संबंधो शक्तिरेव वा। आश्रयः अवधिः उद्देश्यं संबंधः शक्तिः यथा यथं विभक्त्यर्थाः सुपां कर्मेति भाष्यतः। अस्यां कारिकायां वा इत्युक्ते वस्तुतः, वा इत्युक्ते वस्तुतः शक्तिः एव विभक्तीनाम् अर्थः। कारकत्व शक्तिः, करणत्व शक्तिः, संप्रदानत्व शक्तिः, अपादानत्व शक्तिः, इयं शक्तिरेव विभक्तीनाम् अर्थः। न तु वा इत्यस्य विकल्पार्थकत्वं न वर्तते। वा अर्थात् वस्तुतः
शक्ति एव यथा यथं विभक्त्यर्थः। अधुना तथा शक्ति शक्तिमत् कारकम शक्ति कारकम इति कथं स्वीक्रियते? यतोहि सप्तमी पंचम्यौ कारक मध्ये इत्यत्र शक्तिमत् कारकम इति स्वीकृते कर्तृत्व शक्तिमत् कश्चन एक एव भवति। अतः कारक मध्ये इत्युक्ते कर्तृद्वय मध्ये अयम् अर्थः स्यात्। तर्हि अद्य भुक्त्वा द्वयह्ने भुङ्क्ते इति प्रयोगः नैव स्यात्। अतः शक्तिः इत्युक्ते कर्तृत्व शक्तिः, कारक शब्दस्य कर्तृत्व शक्तिः अयम् अर्थः अंगीकृतः। कथं? यतोहि शक्तिमत् अर्थस्य सूत्रार्थे समन्वयः भवितुं नार्हति। एतत् नवीनमतं। प्राचीनैः अर्थानुरोधात् क्वचित् शक्तिमत् अयम् अर्थः, क्वचित् च शक्तिः अयम् अर्थः अंगीक्रियते। तद्वदेव अत्र यदि वृत्तिमत्वरूपार्थवत्वस्यैव उत्तरसूत्रेऽपि अर्थवत् शब्देन ग्रहणं स्यात् तर्हि न केवलाः कृतस्तद्धिता वा अर्थवन्तः इति भाष्यकथनम् असङ्गतं स्यात्। अतः शब्दानुरोधात् शब्दाधिकारात् अर्थवत् सूत्रे अर्थवत् पदस्य भिन्नः अर्थः, अत्र सूत्रे अर्थवत् पदस्य भिन्नः अर्थः। अन्यत्र प्रमाणं वदामि। यदा तथा किमर्थं भवति चेत् विवक्षा यदा भवति तदा अर्थाधिकारः, यदा विवक्षा न भवति तदा शब्दाधिकारः। तथा ही शेषे षष्ठी इति सूत्र व्याख्यानावसरे भगवता भाष्यकृता कः शेष पदार्थः? तर्हि कर्माद्यन्येभ्यः अर्थाः शेषः इत्युक्त्वा कर्मादीनाम् अविवक्षा शेषः इत्युक्तम्। अयं कर्मादीनाम् अविवक्षा शेषः इति भाष्यस्य कैयटाचार्यैः अर्थः कृतः यत् सर्वोऽपि सम्बन्धः क्रियाकारक भाव मूलक एव। यह कश्चन संबंधः स्वस्वामी भाव संबंधः, जन्यजनक भाव संबंधः, राज्ञः पुरुषः इत्यत्र स्वस्वामी भाव संबंधः वर्तते। तर्हि भाष्यकारः कथयति राजा ददाति, राजा पुरुषाय ददाति इति राजा कर्ता पुरुषः संप्रदानम्। तर्हि अत्रापि स्वत्व हेतु दान क्रियाकारक भाव मूलकः स्वस्वामी भावादि संबंधः वर्तते। तर्हि अत्रापि संबंधः क्रियाकारक भाव मूलक एव। तर्हि अधुना शेष पदार्थः कः? तर्हि यदा क्रियाकारक भाव संबंधस्य अविवक्षा स्वस्वामी भावादि संबंधस्य विवक्षा भवति तदा स शेषः। अर्थात स्वस्वामी भाव संबंधे यदा क्रियाकारक भाव मूलकत्वं न विवक्ष्यते तदा स संबंधः शेषः। यदा स्वस्वामी भाव संबंधे क्रियाकारक भाव संबंध मूलकत्वं विवक्ष्यते तदा स न शेषः। तर्हि अधुना एकदा स्वस्वामी भाव संबंधः शेषः भवति, एकदा न भवति। तत्र किं कारणं? विवक्षा
विवक्षा विवक्षे एव कारणे स्तः। यदा स्वस्वामी भावादि संबंधे क्रियामूलकत्व विवक्षा तदा स न शेषः। यदा तु स्वस्वामी भाव संबंधे क्रियामूलकत्व विवक्षा न वर्तते तदा स शेषः। पश्यन्तु, राज्ञः पुरुषः इत्यत्र यः स्वस्वामी भावः संबंधः स शेषः अस्ति न वा राहुल जी? महोदय अस्ति न वा? अस्ति। अतः तत्र षष्ठी भवति। अधुना पश्यन्तु, राजपुरुषः इत्यत्र स्वस्वामी भाव संबंधः प्रतीयते न वा? प्रतीयते। प्रतीयते, किंतु तत्र षष्ठी न भवति। कथं? यतोहि राजपुरुषः इत्यत्र प्रतीयमानः यः स्वस्वामी भाव संबंधः स क्रियाकारक भाव मूलकः वर्तते इति कृत्वा न शेषः। अतः शेषे अर्थे षष्ठी न भवति। उपगोः अपत्यम् इत्यत्र यः जन्यजनक भाव संबंधः स क्रियाकारक भाव मूलकः नास्ति। अतएव उपगु शब्दात् षष्ठी भवति उपगोः अपत्यम्। औपगवः इत्यत्र क्रियाकारक भाव जन्यजनक भाव संबंधः बोध्यते न वा? बोध्यते, किंतु तत्र षष्ठी न भवति। न भवति। आम्। यतोहि ससंबंधः अधुना प्रातिपदिकार्थ संपन्नः। औपगवः इत्यत्र जन्यजनक भाव संबंधः प्रातिपदिकार्थः। चित्रगुः इत्यत्र स्वस्वामी भाव संबंधः प्रातिपदिकार्थः। राजपुरुषः इत्यत्र स्वस्वामी भाव संबंधः प्रातिपदिकार्थः। इत्युक्ते क्रियाकारक भाव मूलकः वर्तते। क्रियाकारक भाव मूलकत्वेन जन्यजनक भाव संबंधः स्वस्वामी भाव संबंधः यदा विवक्षितो भवति तदा न षष्ठी प्रवर्तते इति विवक्षा विवक्षेव कारणे स्तः। तद्वत् अत्रापि यदि अर्थम् अविवक्षित्वा केवलं शब्दस्यैव अधिकारः क्रियते तदा तस्यैव शब्दस्य अत्र भिन्नः अर्थः। यदा अर्थं विवक्ष्य यदा अर्थविशिष्टस्य शब्दस्य अधिकारः तदा तु अर्थाधिकारः। तर्हि अत्र प्राचीनैः तत्र विवक्षा विवक्षयोः किञ्चित् गमकम् अपेक्षते। स्वेच्छया विवक्षा अविवक्षा वा कर्तुं न शक्यते। अत्रापि कृत्तद्धित समासाश्च इति सूत्रेपि अर्थस्य अविवक्षाकरणे तात्पर्यं वर्तते। न केवलाः कृतस्तद्धिता वा इति सूत्रस्थं भाष्यम् अस्ति गमकम्। अतः अर्थं अविवक्षित्वा शब्दस्य अधिकारः इति प्राचीनमतम्। एवञ्च प्राचीनैः पूर्वसूत्रे अर्थवत् पदस्य भिन्नार्थकत्वम्, उत्तरसूत्रे भिन्नार्थकत्वम्, एवञ्च एकस्यैव अर्थवत् पदस्य द्वयोः अर्थयोः शक्ति स्वीकृता इति एकम्, शब्दाधिकारः आश्रितः इति द्वितीयम्, अर्थवत् शब्देन उपस्थितिद्वयं स्वीकृतम् इति तृतीयम्। एतदपेक्षया लाघवात् उभय सूत्र साधारणम् एकमेव अर्थवत्वं भवतु। तच्च अर्थवत्वम् एतत् संज्ञा फलभूत विभक्तितर समभिव्यहारानपेक्षया लोके अर्थ विषयक बोधजनकत्व रूपम् अर्थवत्वम्। तदा शब्दाधिकारः न कर्तव्यः भवति, अर्थात अर्थस्य अविवक्षा न करणीया भवति। अर्थवत् पदस्य वृत्तिद्वयं न कल्पनीयं भवति, उपस्थितिद्वयं न कल्पनीयं भवति इति कृत्वा एतादृशार्थवत्व स्वीकारे
एतत् संज्ञा फलभूत विभक्तीतर समभिव्यहारानपेक्षया लोके अर्थ विषयक बोधजनकत्व रूपार्थवत्व स्वीकारे महद्लाघवं वर्तते तदनुरोधात् एतादृशार्थवत्वमेव स्वीकार्यम्। एवंच अस्मिन् कल्पे प्रत्यय पर्युदासः अपि न कर्तव्यो भवति इति महल्लाघवम्। कथम्? एतस्य संज्ञा एतत् संज्ञा फलभूता या विभक्ति सा एतत् संज्ञा फलभूत विभक्ति तस्मात् इतर समभिव्यहारानपेक्षया लोके अर्थ विषयक बोधजनकत्वम् अर्थवत्वम्। अधुना प्रत्यय पर्युदासः न क्रियते, केवलं धातु भिन्नं प्रत्ययान्त तदादि भिन्नं अर्थवत् शब्द स्वरूपं प्रातिपदिकं भवति। तदा हरिषु इत्यत्र सु इत्यस्य प्रातिपदिक संज्ञा वक्तुं न शक्यते, यतोहि सु इत्यस्य प्रातिपदिक संज्ञा तत्फलभूता विभक्ति उत्पत्स्यमान सुविभक्ति तदितर हरि तत्समभिव्यहारापेक्ष्यैव लोके अर्थ विषयक बोधजनकत्वं वर्तते। अतः हरिषु इत्यत्र शु इत्यस्य करोषि इत्यत्र षि इत्यस्य प्रातिपदिक अर्थवत्वाभावादेव प्रातिपदिक संज्ञा न भविष्यति। अतः तदर्थं प्रत्यय पर्युदासः न कर्तव्यः। एवंच पाणिनिना यः प्रत्यय पर्युदासः कृतः स प्रत्यय पर्युदासः प्रत्ययान्त तदादि पर्युदासाभिप्रायेण प्रत्यय पर्युदासः कृतः वर्तते। एवंच अधुना नागेश मते प्रत्यय इति पदस्य आवृत्तिरपि न अपेक्षते प्रत्ययान्त तदादि एतादृशार्थ संपादनाय। तत्र अ इति भिन्नं पदं प्रत्यय इति भिन्नं पदम् एवंच तत्र प्रत्यय ग्रहणे यस्मात् स विहितस्तदादेस्तदन्तस्य ग्रहणम् अनया परिभाषया तदाद्यंसम् उपस्थाप्य तदन्त विधिं कृत्वा प्रत्ययान्त तदादि भिन्नम् अयमर्थः भविष्यति। एवंच अधुना नव्यानान्नये एकम् अपरमपि अनुकूलं भवति यत् यदा प्रत्यय पर्युदासः आसीत् प्राचीनानान्नये तदा अप्रत्यय अप्रत्यय इति स्थिते अधुना आवृत्त भूत प्रत्ययमादाय तदाद्यंसस्य उपस्थितिः। अधुना प्रथमः यः प्रत्ययः वर्तते तमादाय तदाद्यंसस्य उपस्थितिः न भवति इति शंका भवतां न जाता? उत्तम जी, अधुना यदा प्रत्यय पदस्य आवृत्तिः क्रियते तदा अप्रत्यय अप्रत्यय एवं भवति। अधुना द्वितीयः यः प्रत्ययः तत्र तदन्त विधिं कृत्वा प्रत्ययान्त तदादि अयमर्थः। प्रथमः यः प्रत्ययः वर्तते तत्रापि तु प्रत्यय मात्रवृत्ति विषयता प्रयोजकत्वम् अस्ति, तर्हि तत्रापि तदाद्यंसस्य उपस्थितिः कुतो न भवति? एवंच प्रत्ययान्त तदादि भिन्नम् एतादृशार्थ एव स्यात्, न तु प्रत्यय भिन्नं प्रत्ययान्त तदादि भिन्नम् इति प्राचीनानान्नये। इदानीम् इयं शंकापि कर्तुं न शक्यते, यतोहि नव्यानान्नये प्रत्यय पर्युदास अपेक्षित एव नास्ति कि आवृत्ति प्रत्यय पदस्य निषेधार्थकस्य आकारस्य वा आवृत्तेः आवश्यकता न भवति। अतः एकमेव प्रत्यय पदं वर्तते, तथा च तत् प्रत्यय मात्र वृत्ति विषयता प्रयोजकम् अस्ति। अतः तत्र तदाद्यंसस्य उपस्थितिः भविष्यति। तथा च प्रत्ययान्त तदादि भिन्नम् अयमर्थः इष्ट एव इति प्रत्यय पर्युदासाभावे एतादृश शंकायाः पूर्वोक्तायाः शंकायाः निरासः सुतरां सिद्ध्यति इति कृत्वा महल्लाघवम्। तस्मात् एतत् संज्ञा फलभूत विभक्तीतर समभिव्यहारानपेक्षया लोके अर्थ विषयक बोधजनकत्व रूपमेव अर्थवत्वं स्वीकार्यम्। परं प्राचीनैरपि वदिष्यते यत् अस्माकन्नयेपि प्रत्यय पदस्य आवृत्तेः आवश्यकता न वर्तते, अस्माभिरपि वृत्तिमत्वम् अर्थवत्वम् इत्येव स्वीक्रियते। तदापि प्रत्यय पर्युदासः अपि अस्मन्नये विफल एव,
इति तेषां मत निरूपणावसरे विस्तरेण प्रतिपादयिष्यामि। तर्हि अधुना एतादृशार्थवत्वस्य समन्वयः एकत्र क्रियते। यस्य प्रातिपदिक संज्ञा चिकीर्षिता तत् एतत् शब्देन ग्राह्यम्। एवञ्च एतस्य संज्ञा एतत् संज्ञा, यथा राम इत्यस्य प्रातिपदिक संज्ञा चिकीर्षिता, अतः एतत् शब्देन राम इत्यस्य ग्रहणम्। एवञ्च एतस्य राम इत्यस्य संज्ञा प्रातिपदिक संज्ञा, तत्फलभूता विभक्तिः उत्पत्स्यमान स्वादि विभक्तिः तद इतरः घटपटादिः तत्समभिव्यहारानपेक्षया लोके अर्थ विषयक बोधजनकत्वं राम शब्दस्य वर्तते, अतः तत्र अर्थवत्वम् अस्ति। अत्र भवतां प्रश्नस्य यत् प्रकृतिमात्रस्य राम इत्यस्य लोके अर्थ विषयक बोधजनकत्वं न वर्तते, यतोहि अपदं न प्रयुञ्जित इति निषेध प्रवृत्त्या प्रकृतिमात्रस्य प्रयोगो न भवति। अतएव न केवला प्रकृतिः प्रोक्तव्या न केवलः प्रत्ययः इति भाष्यकारस्य वचनमपि संगच्छते। एवञ्च राम प्रकृतिमात्रे राम शब्दे एतत् संज्ञा फलभूत विभक्तितर समभिव्यहारानपेक्षया लोके अर्थ विषयक बोधजनकत्वं न वर्तते, लोके तस्य पदत्वाभावेन प्रयोगानर्हत्वात्, अतः तत्र कथम अर्थवत्वम् अस्ति नव्यानान्नये। तर्हि उच्यते यत् लोके अर्थ विषयक बोधजनकत्वम् इत्यत्र बोधजनक योग्यत्वम् एतावत् पर्यन्तम् अनुधावनं कर्तव्यम्। एतत् संज्ञा फलभूत विभक्तितर समभिव्यहारानपेक्षया लोके अर्थ विषयक बोधजनक योग्यत्वम्। एवञ्च अधुना अर्थ विषयक प्रकृति मात्रस्य लोके अर्थ विषयक बोधजनकत्वाभावेपि योग्यता तु अस्ति एव, योग्यतानां संभावना। यदि राम शब्दात् सुप्रत्ययः उत्पन्नश्चेत् तस्य पदत्वेन प्रयोगार्हत्वात् तस्मात् लोके अर्थबोधः स्यात् इति तु संभावना तु अस्ति एव। अतः अत्र अर्थ विषयक बोधजनकत्वम् इत्यस्य अर्थ विषयक बोधजनन योग्यता, अर्थ विषयक बोधजनन योग्यता एतादृशः अर्थः। हाँ, यदि अयम् अर्थः स्वीक्रियते तर्हि लोके अर्थविषयक बोधजनकत्वम् इत्यस्य अर्थः यदि तथा स्यात् तर्हि खपुष्पं सचसिंहम् इत्यादीनां कथम् अर्थवत्वं स्यात्, कथं तस्य प्रातिपदिकत्वं वा कथं सूत्पत्तिः स्यात्, तद् अग्रे वक्ष्यते। बौद्धार्थमादाय भविष्यति, तद् अग्रे बोधयिष्यते। ज्ञायते, परन्तु मम प्रश्नः तर्हि तत् अत्र बुद्धिस्थं किमपि पदप्रयोज्यं खलु? न न न, अधुना अर्थः द्विविधः, बौद्धः बाह्यश्च। तर्हि अर्थ विषयक बोधजनन योग्यत्वम् इत्यस्य बौद्धार्थ विषयक बोधजनन योग्यत्वं, बाह्यार्थ विषयक बोधजनन योग्यत्वं। तर्हि शसशृङ्गे बाह्यार्थ विषयक बोधजनन योग्यत्वाभावेपि बौद्धार्थ विषयक बोधजनन योग्यत्वं तु अस्ति एव। आमां, तदेव कथयामि यद् बौद्ध अर्थविषयक बोधजनकत्वम् इति वक्तव्यं तर्हि न। अधुना अर्थपदेनैव उभयविध अर्थस्य ग्रहणं, बौद्धार्थस्यापि बाह्यार्थस्यापि। तर्हि स्यात्। अस्तु अस्तु। हा, तर्हि एवञ्च अधुना समन्वयः जातः। अत्र उच्यते यत् लघुशब्देन्दुशेखरे एतत् संज्ञा फलभूत विभक्तितर समभिव्यहारानपेक्षया लोके अर्थ विषयक बोधजनकत्वम् अर्थवत्वम् इति उक्तमस्ति। शब्दरत्न ग्रंथे केवलं विभक्तितर समभिव्यहारानपेक्षया लोके अर्थ विषयक बोधजनकत्वम् इति उक्तम्। एतत् संज्ञा फलभूत इति पदं नास्ति,
अयम अभिप्रायः यत् एतत् संज्ञा फल भूतत्वं विभक्तौ शेखर ग्रंथे प्रदत्तं वर्तते। एतत् संज्ञा फलभूता या विभक्ति, एतस्य संज्ञा एतत् संज्ञा एतत् संज्ञायाः फलभूता विभक्तिः, एतत् संज्ञा फलभूता विभक्तिः, कुंभद भावेन फलभूत विभक्तिः, तत्समभिव्यहारानपेक्षया लोके अर्थ विषयक बोधजनकत्वम्। शब्दरत्न ग्रंथे तु केवलं विभक्तितर समभिव्यहारानपेक्षया लोके अर्थ विषयक बोधजनकत्वम् एतावदेव उक्तमस्ति। तर्हि तथा किमर्थम् उक्तं? तर्हि उच्यते यत् विभक्तौ एतत् संज्ञा फलभूतत्वम् उपलक्षणं वर्तते, न तु विशेषणम्। विभक्तौ एतत् संज्ञा फलभूतत्वम् उपलक्षणमस्ति, विशेषणं न वर्तते। यदि विशेषणं स्यात् तर्हि अन्योन्याश्रयः। पश्यन्तु, अर्थवत् अधुना एतस्य संज्ञा एतत् संज्ञा माने अर्थात राम इत्यस्य संज्ञा प्रातिपदिक संज्ञा। यदि अर्थवत्वं स्यात् तदा प्रातिपदिक संज्ञा स्यात्, यदि प्रातिपदिक संज्ञा स्यात् तदा अर्थवत्वं स्यात्। तर्हि अर्थवत्वं प्रातिपदिक संज्ञाम् अपेक्षते, प्रातिपदिक संज्ञा च अर्थवत्वम् अपेक्षते इति कृत्वा अन्योन्याश्रयः। अतः एतत् संज्ञा फलभूत विभक्तित्वं विभक्तौ न विशेषणम् अपितु उपलक्षणम्। उपलक्षणं नाम इतर व्यावर्तकत्वे सति तत्पदजन्य बोधा विषयत्वम्। अधुना एतत् संज्ञा फलभूत विभक्तितर इति वाक्यजन्य बोध विषयत्वं तत्र नास्ति, किन्तु इतर व्यावर्तकत्वम् अस्ति। तर्हि अधुना विभक्तौ यत् एतत् संज्ञा फलभूतत्वम् उपलक्षणं तस्य किं प्रयोजनं? केवलं विभक्तितर समभिव्यहारानपेक्षया लोके अर्थ विषयक बोधजनकत्वम्। एकं यत्र वक्तव्यमस्ति, उपलक्षणस्य यदा अस्माकं गुरवः अस्मान् अपाठयन् तदानीम् उपलक्षणस्य 12 लक्षणानि मया लिखितानि आसन्। गुरुचरणानां मुखात् तत्तत् प्रसंगे उपलक्षणस्य यद् यद् लक्षणं मया लब्धं तत् सर्वं लक्षणम् आहत्य 12 संख्याकम् आसीत्। तर्हि उपलक्षणं क्वचित् वेदान्तसारे भवद्भिः अविद्यमानत्वे सति इतर व्यावर्तकत्वे सति विधेय अनन्वयित्वं, क्वचित् स्वबोधकत्वे सति स्वेतर बोधकत्वम् उपलक्षणम् इति बहुत्र उपलक्षणस्य भिन्नं भिन्नं लक्षणं वर्तते। तस्य तत्र तत्र प्रयोजनमपि अस्ति। विशिष्य भूषणसारे एव प्रायः उपलक्षणस्य अनेकानि लक्षणानि उपलभ्यन्ते। अतः विभक्तौ यत् एतत् संज्ञा फलभूतत्वम् इति उपलक्षणमस्ति, तस्य किं प्रयोजनं? केवलं विभक्तितर समभिव्यहारानपेक्षया लोके अर्थ विषयक बोधजनकत्वम् अर्थवत्वम्। तर्हि विभक्ति इत्युक्ते राम शब्दात् उत्पत्स्यमाना सुविभक्ति तदितर घटपटादि तत्समभिव्यहारानपेक्षया लोके अर्थ विषयक बोध जनन योग्यत्वं राम शब्दे अस्ति, अतः तत्र अर्थवत्वम् आगतं, तस्मात् तस्य प्रातिपदिक संज्ञा स्यात्। तर्हि उच्यते यदि विभक्तौ एतत् संज्ञा फलभूतत्वम् इति उपलक्षणं न स्यात् तर्हि राज्ञः पुरुषौ अथवा पुरुषः इति वाक्य घटक राज्ञः पुरुष इत्यस्य प्रातिपदिक संज्ञायाः आपत्तिः। कथम्? अधुना विभक्तिः इत्युक्ते औविभक्ति तदितर घटपटादि तत्समभिव्यहारानपेक्षया लोके अर्थ विषयक बोध जनन योग्यत्वं वर्तते
राज्ञः पुरुष इत्यस्य, तस्मात् तस्य अर्थवत्वं स्यात् एवञ्च अर्थवत्व निबन्धना प्रातिपदिक संज्ञा स्यात्। यदा एतत् संज्ञा फलभूतत्वं विभक्तौ उपलक्षणं दीयते, उपलक्षणतया एतत् संज्ञा फलभूतत्वम् उपादीयते, तदा तु व्यावर्तकं भवति। कथम्? एतस्य संज्ञा एतत् संज्ञा, तर्हि यस्य प्रातिपदिक संज्ञा चिकीर्षिता तत् एतत् पदेन ग्राह्य। राज्ञः पुरुष इति वाक्य घटक विसर्गरहितस्य राज्ञ पुरुष इत्यस्य प्रातिपदिक संज्ञा चिकीर्षिता वर्तते। तत्फलभूता विभक्तिः उत्पत्स्यमान स्वादि विभक्तिः तदितर भवति पुरुष शब्दात् समागता सुविभक्तिः तत्समभिव्यहारापेक्षयैव लोके अर्थ विषयक बोधजनकत्वं वर्तते। राज्ञ पुरुष इत्यस्य अनपेक्षया नास्ति, अतः इति कृत्वा अर्थवत्वाभावात् प्रातिपदिक संज्ञा न भवति। एवञ्च राज्ञः पुरुषौ, राज्ञः पुरुषः इत्येतत् वाक्य घटक राज्ञः पुरुष इत्यस्य प्रातिपदिक संज्ञा वारणाय विभक्तौ एतत् संज्ञा फलभूतत्वं विशेषणं देयम्। अपरः प्रश्नः यत् नय द्वयस्योपादानं किमर्थम्? एतत् संज्ञा फलभूत विभक्तितर, अत्र नयर्थः वर्तते इतर, एवञ्च अनपेक्षया इत्यत्रापि नयर्थः वर्तते, एवञ्च नयद्वयस्य इत्यस्य अर्थः नयार्थक द्वयस्योपादानं किमर्थम्? वस्तुतः नय द्वय नास्ति, टीका ग्रंथेषु यह नय द्वय इति वर्तते तस्य अर्थः नयार्थक द्वयस्योपादानं किमर्थम्? ये नयार्थक द्वयस्योपादानं न क्रियते तदा अर्थवत्व स्वरूपं भवति। एतत् संज्ञा फलभूत विभक्ति समभिव्यहारापेक्षया लोके अर्थ विषयक बोधजनकत्वम् अर्थवत्वम्। तदानीमपि राम इत्यस्य प्रातिपदिक संज्ञायाः सिद्धिः भवति। राजपुरुषः इत्येतत् वाक्य घटक राजपुरुष इत्यस्य प्रातिपदिक संज्ञायाश्च व्यावृत्तिर्भवति। तर्हि उच्यते यत् दधि मधु लिह दुह इत्यादीनां प्रातिपदिक संज्ञानस्य अव्याप्तिः कथम्? यतोहि दधि इत्यस्य प्रातिपदिक संज्ञा चिकीर्षिता, तर्हि एतत् पदेन दधि शब्दस्य ग्रहणं, तर्हि एतस्य दधि इत्यस्य प्रातिपदिक संज्ञा तत्फलभूता विभक्तिः उत्पत्स्यमान सुविभक्ति तत्समभिव्यहारापेक्षया लोके अर्थ विषयक बोधजनकत्वं दधि शब्दस्य नास्ति। सुरहितेनापि दधि शब्देन लोके अर्थ विषयक बोधः जायते। दधि आनय, अत्र सुप्रत्ययः नास्ति, तथापि दधि आनय इत्येतद् वाक्य घटकः दधि शब्दः अर्थं बोधयति। मधु आनय, लिट् गच्छति, दुह आगच्छति, धुक् आगच्छति, बोधः भवति। एवञ्च एतत् संज्ञा फलभूत विभक्तिः सुविभक्ति तत्समभिव्यहारापेक्षया लोके अर्थ विषयक बोधजनकत्वाभावस्य दधि शब्दे मधु शब्दे लिह शब्दे दुह शब्दे असत्वात् तेन तेषां प्रातिपदिक संज्ञा न स्यात्। अतः निषेध मुखेन प्रवृत्ति बोधनाय अर्थवत्व स्वरूपे नयर्थ द्वयस्योपादानं नयर्थक द्वयस्योपादानं कृतम्। यदा क्रियते तदा तु न दोषः, यतोहि एतस्य संज्ञा दधि इत्यस्य प्रातिपदिक संज्ञा तत्फलभूता विभक्तिः उत्पत्स्यमान सुविभक्ति तदितर घटपटादिः तत्समभिव्यहारानपेक्षया लोके अर्थ विषयक बोधजनकत्वं वर्तते इति कृत्वा दधि शब्दे मधु शब्दे अर्थवत्वस्य सत्वेन तत्र प्रातिपदिकत्वं सिद्ध्यति। अतः दधि मधु इत्यादौ प्रातिपदिकत्व सिद्ध्यर्थम अर्थवत्व स्वरूपे
नयर्थद्वयस्योपादानम्। कालः कालः संजातः, इतः अग्रे श्वः निवेदयिष्यामि। यदि जिज्ञासूनां केषाञ्चित् विदुषां वा जिज्ञासाः सन्ति चेत् कृपया वदन्तु। उत्तम जी। आम् गुरुजी, श्रूयते। अस्ति जिज्ञासा? महोदय, एकः प्रश्नः अस्ति। यदि हाँ हाँ, वदतु वदतु, साधु साधु। यदि एवं अस्माकं शब्दाधिकारपक्षः अस्ति तर्हि समर्थानां प्रथमात् वा तत्र सामर्थ्यं नाम भिन्नम् अस्ति, समर्थपदविधि तत्र भिन्नम् अस्ति। तर्हि तत्र समर्थपदग्रहणं मास्तु, इतः समर्थपदं तत्र गमिष्यति। पुनः तत्र शब्दाधिकारः अस्ति इति कृत्वा तस्य अर्थस्य पुनः भेदः भविष्यति, कृतसन्धिकार्यरूपं सामर्थ्यं भविष्यति। भोः, अधुना समर्थानां प्रथमात् इत्यस्यापि आवश्यकता वर्तते, समर्थः पदविधि इत्यस्याः परिभाषायाः अपि आवश्यकता वर्तते। अधुना एकेन समर्थ शब्देन उभयविधः अर्थः प्रतिपादयितुं न शक्यते। पश्यन्तु, समर्थः पदविधि इति सूत्र घटक समर्थ पदस्य अर्थः समर्थाश्रित इति वर्तते लक्षणया। सामर्थ्यञ्च एकार्थी भावरूपं विवक्षितम्। एवञ्च पद संबंधी विधिः समर्थाश्रितो भवति, अर्थात एकार्थी भावाश्रितो भवति इति अर्थः। समर्थानां प्रथमाद् इत्यत्र समर्थानाम् इत्यस्य कृतसन्धिकार्याणाम् अयम् अर्थः। एवञ्च अधुना सौत्थितिः इत्यादि प्रयोगसिद्ध्यर्थं कृतसन्धिकार्यत्वरूपं सामर्थ्यमपि आवश्यकम्। एवञ्च सुन्दरः सौत्थितिः यदा विशेषणवाचक पदस्य प्रयोगः क्रियते तदा सामर्थ्याभावे तद्धितवृत्तिः न स्यात्। अतः तद्वारणाय समर्थ परिभाषया समर्थ पदस्य उपस्थितिरपि अपेक्षते। अधुना एकेन समर्थ शब्देन कृतसन्धि कार्यत्व रूपं सामर्थ्यम् एकार्थी भाव रूपं सामर्थ्यं वा बोधयितुं न शक्यते। तदर्थं किमर्थं तत्र किं कर्तव्यं भवद्भिः स्यात्? समर्थ शब्दस्य आवृत्तिः करणीया। एवञ्च समर्था इत्यत्र पंचम्यन्तता कल्पनीया। एवञ्च कृतसन्धि कार्य रूप समर्था कृतसन्धि कार्य रूपार्थ वाचकत्वम् अपरस्य समर्थ शब्दस्य स्वीकर्तव्यम् इति प्रतिसूत्रं स्वीकर्तव्यं भवति इति कृत्वा महल् गौरवं स्यात्। तस्मात् समर्थ परिभाषया समर्थ इति पदस्य उपस्थितिः समर्थानां प्रथमाद् वा इति संपूर्ण सूत्रस्य अधिकारे एव लाघवम् अस्ति इति कृत्वा तथा न कृतम्। अस्तु महोदय, अवगतम्। अन्येषां? महोदय, हाँ, अनित्य शब्दस्य स्थलभेदे भिन्नाः अर्थाः भवन्ति। आहोस्वित् इष्टस्थले प्रवृत्तिः, अनिष्टस्थले न न अप्रवृत्तिः। तत्र अनित्य शब्दस्य तत्तदस्थलेषु भिन्नः भिन्नः अर्थः। अस्तु। क्वचित् अनित्य शब्दस्य प्रागभाव प्रतियोगित्वे सति ध्वंस प्रतियोगित्वम् अयम् अर्थः। यथा घटः अनित्यः, तत्र इष्टस्थले प्रवृत्तिः अनिष्टस्थले अप्रवृत्तिः इति तु न। अर्थात अनित्य इत्यस्य प्रागभाव प्रतियोगित्वं घटे वर्तते, ध्वंस प्रतियोगित्वम् अपि अस्ति। एवञ्च अनित्य शब्दस्य अर्थः उत्पत्ति विनाश सहितम्।
अयमपि अर्थः। तर्हि अधुना घटः अनित्यः इत्यत्र उत्पत्तिविनाशसहितः घटः अयम् अर्थः वक्तुं शक्यते। तस्य तत्रैव पर्यवसानं प्रागभावप्रतियोगित्वे सति ध्वंसप्रतियोगित्वम् अनित्यत्वम्। एवञ्च क्वचित् प्रागभावप्रतियोगित्वे सति ध्वंसप्रतियोगित्वं नित्यत्वम् अनित्यत्वं स्वीक्रियते। अत्र परिभाषायां नियमे वा तादृशः अनित्यपदार्थः नान्वेति। मम आशयः यत् सूत्रादीनां विषये न्यायादीनां विषये च सूत्रादीनां विषये न्यायादीनां विषये सर्वत्र अनित्य शब्दस्य इष्टस्थले प्रवृत्तिः अनिष्टस्थले अप्रवृत्तिः। तदतिरिक्त स्थले यथा घटः अनित्यः, अत्र तु प्रागभाव प्रतियोगित्वे सति ध्वंस प्रतियोगित्व रूपम् अनित्यत्वं स्वीकार्यम्। आम् स्पष्टम्। अवगतम्? आम् अवगतं महोदय। यदि वेदांत शास्त्रे घटः अनित्यः, अनित्यः इत्युक्ते मिथ्या, तर्हि प्रतिपन्नोपाधौ त्रैकालिक निषेध प्रतियोगित्व रूपं मिथ्यात्वम् अनित्यत्वं वा तत्र वक्तव्यम्। प्रतिपन्नोपाधौ त्रैकालिक निषेध प्रतियोगित्व रूपं मिथ्यात्वम् अनित्यत्वं वा तत्र वक्तव्यम्। अवगतम्? आम्। तर्हि अत्रैव स्थापयामि। आदिशिव समारंभां शंकराचार्य मध्यमाम् अस्मदाचार्य पर्यन्तां वन्दे गुरु परंपराम्। अहं स्वकीयां वाक् पुष्पांजलिं पूज्यानां गुरुचरणानां चरणारविन्दयोः समर्प्य सर्वान् विदुषश्च प्रणम्य अत्रैव विरमामि। स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः। रामकृष्णाय ते